समिन्धताम् पुनर्ब्रह्माणो वसुनीतयज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः शतमानम् भवति शतायुः पुरुषः शतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति. Wish you all happy and prosperous New Year. नूतन आंग्ल संवत्सरे सर्वेषां भक्त महाजनानां देवपितृकार्येषु श्रद्धा भक्ति प्राप्तिरस्तु. नूतन संवत्सरे सर्वेषां धनकनक वस्तु वाहनादि लक्ष्मी कटाक्षता फलसिद्धिरस्तु. नूतन वर्षे अष्टैश्वर्य प्राप्तिरस्तु. नूतन संवत्सरे सर्वेषां भक्तमहाजनानां अरोग दृढगात्रता सिद्धिरस्तु. तथास्तु.